ओम नमो भगवते वासुदेवाय। श्रीमद्भगवद्गीता षोडश अध्याय दैवासुर संपद विभाग योग। श्री भगवानुवाच अभयं सत्व संशुद्धिर ज्ञान योग व्यवस्थितिः दानं दमश्च यज्ञश्च स्वाध्यायास्तप आर्जवम् अहिंसा सत्यम क्रोधस्त्यागः शान्तिरपैशुनं दया भूतेषु ललुप्तं मार्दवं ह्रीर्चापलं तेजक्षमा धृतिः शौचमद्रोहनातिमानिता भवन्ति सम्पदं दैवीमभिजातस्य भारत। दम्भो दर्पोऽभिमानश्च क्रोधः पारुष्यमेव च अज्ञानं चाभिजातस्य पार्थ सम्पदमासुरीं दैवी संपद विमोक्षाय निबन्धयासुरीमता मा शूचः संपदं दैवीमभिजातोऽसि पाण्डव। द्वौ भूतसर्गौ लोकेऽस्मिन् दैव आसुर एव च दैवो विस्तरशः प्रोक्तः आसुरं पार्थ मे शृणु। प्रवृत्तिं च निवृत्तिं च जनान विदुरासुरः न शौचं नापि चाचारो न सत्यं तेषु विद्यते असत्यम प्रतिष्ठं ते जगदाहुरणीश्वरम् अपरस्पर संभूतं किमन्यत् कामहैतुकम्। एतां दृष्टिमवष्टभ्य नष्टात्मानोऽल्पबुद्धयः प्रभवन्त्युग्रकर्माणः क्षयाय जगतो हितः काममाश्रित्य दुष्पुरं दम्भमानमदान्वितः मोहाद् गृहीत्वा सद्ग्रहान् प्रवर्तन्ते शुचिव्रतः चिन्तामपरिमेयाञ्च प्रलयान्तामुपाश्रितः कामोपभोगपरमा एतावदिति निश्चितः आशापाशश्वतैरबद्धः कामक्रोधपरायणः इहन्ति कामभोगार्थमन्ययनार्थसञ्चयान् इदमद्य मया लब्धमिमं प्राप्स्य मनोरथम् इदमस्तिदमपि मे भविष्यति पुनर्धनम् असौ मया हतः शत्रुर्हनिष्य चापराणापि ईश्वरहमं भोगी सिद्धोऽहं बलवान् सुखी। आद्यो विजनवानस्मि कोऽन्यस्ति सदृशो मया यक्ष्ये दास्यामि मदिष्ये इत्यज्ञान विमोहितः अनेकचित्त विभ्रान्ता मोहजाल समावृतः प्रसक्ता काम भोगेषु पतन्ति नरकेषु च आत्मसंभाविता स्तब्धा धनमानमदान्वितः यजन्ते नाम यज्ञस्ते दम्भिना विधिपूर्वकम् अहंकारं बलं दर्पं कामं क्रोधं च संश्रितः ममात्मा परदेहेषु प्रदिष्वन्तभ्यसूयकः तानहं द्विषतः क्रूरान् संसारेषु नराधमान् क्षिपाम्यजश्रमशुभानासुरीष्वेव योनिषु आसुरीं योनिमापन्ना मूढा जन्मनि जन्मनि मां प्राप्यैव कौन्तेय ततो यान्त्यधमां गतिं त्रिविधं नरकस्य द्वारं नाशनमात्मनः कामः क्रोधस्तथा लोभस्तस्माद् एतत्त्रयं त्यजेत् एत्वैरविमुक्तः कौन्तेय त्वमदारैस्त्रिभिर्नरः आचरत्यात्मनः श्रेयस्ततो याति परां गतिम्। यः शास्त्रविधिमुत्सृज्य वर्तते कामकारतः न स सिद्धिमवाप्नोति न सुखं न परां गतिम् तस्मात् शास्त्रं प्रमाणं ते कार्याकार्य व्यवस्थितौ ज्ञात्वा शास्त्रविधानोक्तं कर्म कर्तुमिहार्हसि। इति श्रीमद्भगवद्गीतासु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे दैवासुर संपद विभाग योग नाम षोडशाध्यायः।